राज्यं वा पशुस्ताश्यते वा यदानारण्याग्राम्याश्यजे तस्मादज्ञा सर्वहुतरिचः सावानिजग्निरे छन्दा गुम्फिजग्निरे तस्मान्जातुं यद्भुरुकं तद्धूकद्या विकल्पयन्नामुखं किमशासित् किं बाहु किमूरु बाधौ चेते ब्राह्मणोऽस्य मुखमाशीर् बाहुराजन्या शूद्रो अजायत चंद्रमा मनसो जाचक्षुषो सूर्यो अजायत श्रोत्रार्वाहिश प्राणश मुखादनिरजायत नाभ्यासीदन्तरिक्षकं शेष्णो द्योः समवतता पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकामकल्पयन्ना चक्रुखेण हविधादेवादिकमतन्मतावसन्तोषासीत् राज्यं ग्रीष्मैर्वः शरद्भिः सप्ताशासन् परिधयस्त्रीसप्तमिदेवायतकं भुरुकं पशुं यज्ञेन यज्ञमयजन्तदेवास्थानि धर्माणि प्रथमान्यासन्नातये अनाकं महिमानः शचन्त्र पूर्वे साध्याः सन्ति देवादितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं मा द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोखलयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ॐ तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्या